ओम श्री गुरुभ्यो नमः। हरि ओम। मंदस्वहोत्रात् अनोजोषम् अंधसः अध्वर्यवः सः पूर्णाम् अष्टि आसितं तस्मै एतं भरत तत् वशः दधिः होत्रात् स्वं द्रविणः दहापिब ऋतुभिः यम् उङ्गिति पूर्वम् अहो वेतम् इदं हवे सः इत उङ्गिति हव्याः दधिः यः नाम पत्यात् अध्वर्योभिः प्रस्थितं सौम्यं मधुपोत्रात् अपात् होत् मेद्यन्तु ते वह्नजायेभिः ईयासे अरीशन्यन्न वीळयस्व वनस्पते आयूया धृष्णो इति अभिगूर्या त्वं नेष्ट्रात् अपात् होत्रात् उत पोत्रात् अमुक्त उत नेष्ट्रात् अजुषिता प्रजाः हितं तुरीयं पात्रम् अमृक्तम् अमर्त्यं द्रविणः दाः विवतो द्राविणः दसः अर्वाञ्चम् अद्यायं वाहनं रथं युञ्जाथः इह वहं विमोचनं पृङ्क्तं हवींषि मधुना आहीकं गतम् अथ सोमं पिबतं वाजिनीवसो इति वाजिनीवसो जोषि अग्निः समिधं जोषि आहुतिं जोषि ब्रह्मजन्यं जोषि स्तुतिं विश्वेभिः विश्वान् ऋतुनः वसो इति महा उशन्न देवान् उषतः पायहविः उत उङ्गिति स्यः देवः सविता सवाज शश्वतत्वं तत् आपाः वह्निः अस्तात् नूनं देवेभ्यः वीहिधाति रत्नम् अथ अभजत् वीति होत्रं स्वस्तौ विश्वस्य हि सृष्टदे देवः ऊर्ध्वः प्रबाहवः पृथुपानिः ससर्ति आपाः चत् अस्य व्रते आनिमृग्राः अयं चत् वाताः रमतेः परिचमन् आशुभिः चित् जानवीमुचाति नूनम् अरीरमत् अतमानं चित् रेतोः अह्यर्षूणां चित् नि अयान अविश्याम् अनोव्रतं सवितुः मोकी अगात् पुनरुति सम् अव्यत् वित्ताता भगिन्ति मत् पुनरुति सम् अव्यत् वित्तातं भयन्ति मध्याकर्तोः नि अधात् शक्मधीराः उत संहार अस्थात् वीरुतोन अदर्थः अरमतिः सविता देवः अगात् नाना ओकांसि दुर्याः विश्वम् आयुः वितिष्ठते प्रभवः शोकाः अग्नेः ज्येष्ठं माता सूनवे भागम् आधात् अनु अस्य केतम् इषितं सवित्रा सम् आवावर्ति विस्थितः ऋगीषुः विश्वेषां कामः चरताम् अमा अभूत् श्वान अपः विकृतं हित्वी अगात् अनोव्रतं सवितुः देव्यस्य त्वया हितम् अप्यम् अपस्वभागं धन्व अनु आमृगयसाः वीतस्थुः वनानि वेभ्यः नकीः अस्य तानि व्रता देवस्य सवितुः मिनन्ति यात् राध्यं वरुणः योनिम् अप्यम् अनिशितं निमिषीजर्भूरानः विश्वाः मार्ताण्डः व्रजम् आपशुः गात् स्थशः जन्मानि अपशुः गात् स्थशः जन्महानि सविता वि अकरित्याकः न यस्य इन्द्रः वरुणः न मित्रः व्रतम् अर्यमा न मिनन्ति रुद्रः न अरः तदः तम् इदं स्वस्ति हुवे देवं सवितारं नमःभिः भगं धिजं वाजयन्तः पुरं धिम्नराशंसः अग्नाः पतिः नः अव्याः अये वामस्य संगथे रगीणां प्रियाः देवस्य सवितुः स्याम अस्मभ्यं तत् दिवः अतुभ्यः पृथिव्याः तदा दत्तं काम्यं राधाः आगात् शम्यत् स्तोत्रेभ्यः आपदे भवति उर्शंस आज सवितः जरित्रे ग्रावः न इव तत् इत अर्थं जरेथे इति गृध्रा इव वृक्षं निधिमन्तम् अच्छ ब्रह्माणा इव विदथे उक्थशसः दूता इव हव्यः जन्या पुरोत्रा प्रातः यावाना रथ्या इव वीरा अजा इव यमावरम् आसचेथे इति मेने जिवेति मेने इव तन्वा शुम्भमाने इति दम्पति जिवेति दम्पति इव कृतविदः जनेषु शृङ्गा इव नः प्रथमा गन्तम् अर्वाक् शफौ इव जर्भूरानातरभिः चक्रवाका इव प्रतिवस्तोः उस्रः अर्वाञ्च आयातं रथ्या इव शक्रा नावा इव नः पारयितं युगा इव नभ्या इव नः उपधिजुवेत्युपधी इव प्रधिजुवेति प्रधी इव श्वाना इव नः अरीशन्या तनूनां खृगाला इव विस्रसाः पातम् अस्मान्
वाता इव अजुर्या नद्या इव रीतिः अक्षीरिवेत्यक्षी इव चक्षुषा आयातम् अर्वाक् हस्तौ इव तन्वेः शम्भाविष्टापादा इव नहानगतं वस्याः अच्छ ओष्ठौ इव मधु आस्ने वदन्तास्तनौ इव पिप्यतं जीवसे नः नासा इव नः तन्वाः रक्षितारा कर्णो इव श्रुतः भूतम् अस्मीति हस्ता इव शक्तिम् अभिसन्ददीति संददी नः क्षाम इव नहासम् अजतं व्रजांसि इमाः गिराः अश्विनः युष्म इन्तीः क्ष्णोत्रेण इव स्वधीतिं संशिशीतं वर्धनानि ब्रह्मस्त्वमं गृत्स मदासाः अक्रण्ण तानि नरः जुजुषाना उपाजातं सोमः पूषणा जनाना रगीनां जनाना दिवः जनाना पृथिव्याः जातो विश्वस्य भुवानस्य गोपो देवाः अकृण्वन् भुवानस्य गोपो देवाः अकृण्वन् अमृतस्य नाभिम् इमौ देवौ जायमानौ जुषन्त इमौ तमांसि गोहतहम् अजुष्टा आभ्याम् इन्द्राः पक्वम् आमासु अन्तरिति सोमा पूषाभ्यां जनत् उत्सृज आसो सोमः पूषणा रजासः विमानं सप्त चक्रं रथम् अविश्वमिन्वं विश्वव्रतं मनसा युज्यमानं तं जिन्वतः वृषणः पञ्चरश्मिं दिवि अन्यः सदानं चक्रे उच्चः पृथिव्याम् अन्यः अधि अन्तरिक्षे तौ अस्मभ्यं पुरवारं पुरोक्षं राडः पोषं वीस्यतहां नाभिम् अस्मेति विश्वानि अन्यः भुवाना जुजाना विश्वम् अन्यः अभिचक्षानः येति सोमः पूषणौ अवातं धियं मेहे युवाभ्यां विश्वाः प्रतानाः जरेम धियं पूषा जिन्वतो विश्वम् इन्वः ऋगिं सोमाः ऋगिपतिः दधातो अवातो देवी अदितिः अनर्वा वाजो इति ये हे सहस्रिणः रथाः सह तेभिः आगहि निगित्वान् सोमपीतरे निगित्वान् वाजो इति आगहि अयं शुक्रः अजामीते गन्ता असि सुन्वतः गृहं शुक्रस्य अद्य गो आशिरः इन्द्रावायो इति निगित्वातः आयातं पिबातं नरः अयं वहं मित्रावरुणः सुतः सोमाः ऋतवृधाः मम इत इह श्रुतं हवं राजा नो अनाभेद्रुहा ध्रुवे सदासि उत्तमे सहस्रस्थोने आसाते इति सचेते इति अनावह्वरं गोमत् उङ्गितिसु नासत्यः अश्ववत् जातम् अश्विना वर्तिः रुद्रः नृपायं न यत् पराः न अन्तारः अदधर्षात् वृषन्वसु इति वृषन्वसु दुःशंसाः मर्त्याः रिपुः तानः आवोल्हम् अश्विनः रयं पिशङ्गसन्दृशं धिष्ण्या वरिवः विदम् इन्द्राः अङ्गामहत् भयम् अभीसत् अपाचुच्यवत् सः हि स्थिरः विचर्षणिः इन्द्राः च मृळयाति नः न नः पश्चात् अघं नशत् भद्रं भवाति नः पुरः इन्द्राः आशाभ्यः परिसर्वाभ्यः अभाजं करत् जेता शत्रुः न विचर्षणिः विश्वे देवासः आगता शृणुता मे इमं हवम् इदं बर्हिः निसीदत तीव्रः वहा मधुमान् अयं शृणोत्तेषो मत्सरः एतं पिबत काम्यम् अम्बि तमे नदी तमे देवि तमे सरस्वती अप्रशस्ताः एव स्मसि प्रशस्तिम् अम्ब नः कृधि त्वेति विश्वा सरस्वती श्रुता आयुंषि देव्यां शृणोत्तेषो मत्स्व प्रजां देवी दिदिढ्ढीनः इमा ब्रह्म सरस्वती जुषस्व वाजिनीवती या ते हेमन्मा कृत्समदाः ऋतवरी प्रिया देवेषु जिह्वाति प्रइतां यज्ञस्य शम्भुवः युवामित् आवृणीमहे अग्निं च हव्यवाहनं द्यावानः पृथिवी इति इमं सिद्धम् अद्य दिवि स्पृशं यज्ञं देवेषु इच्छताम् आवहाम् उपास्थम् अद्रुह देवाः सीदन्तु यज्ञियाः यः अद्य सोमपीतरे कनिक्रदत् जनशं ब्रुवाणः इयर्तिवाचं हरिता एव नावं मङ्गलाः च शकुने भव आसीमा त्वः काचित् अभिभाविष्य आविदत् मा त्वः शेनः उत वधीत् मा पर्णः मा त्वः विदत् इषुमान् वीरः अस्ता पित्र्याम् अनुप्रदिशं कनिक्रदत् मङ्गलाः भद्रवादी वद यः अवक्रन्द दक्षिणतः गृहाणां मङ्गलाः भद्रवादी शकुन्ते मा नहास्तेनः ईशत मा अघशंसः प्रदक्षिणत अभिगृह्णन्ति कारवाः वजाः वदन्तः रतथा शकुन्तलः उभैति वाचो वदति सामगाः एव गायत्रं च त्रैस्तोभं च अनुराजति
उद्गाता एव शकुनिः साम गायसि ब्रह्मपुत्रः एव सवानेषु शंससि वृषा इव वाज्येषुमतीः अपि इत्या सर्वतः नः शकुनिः भद्रम् आवद विश्वतः नः शकुनिः पुण्यम् आवद आवदन् त्वं शकुनिः आवदन् त्वं शकुनिः आवदन् त्वं शकुनिः भद्रम् आवद तूष्णीम् आसीनः सुमतिं चिकिद्धीनः यत् उत पतन् वदासि कर्करिः यथा सोमस्य महातवसं वक्षि अग्निः वह्निं चकर्था विदथे दद्धि देवान् अच्छादीद्यत् युञ्जे अद्रिं शमाये अग्निः तन्वं दुषस्व प्राञ्चं यज्ञं चक्रम वर्धतां गीः समितिभिः अग्निं नमसा दिवस्यन् दिवः शशासुः विदथा कवीनां गृत्सा जाचत तवसे गातुम् ईशुः मजाः दुधिः मेधीरः पोत दक्षः दिवः बन्धोः जनुषा पृथिव्याः अविन्दन् उङ्गिति दर्हतम् अपसु अन्तः देवासः अग्निम् अपसि सुसृणाम् अवर्धयन् भगं सप्त जह्वीः श्वेतं जज्ञानम् अरुषं महित्वा यशं न जातम् अभि आरुः अश्वाः देवासाः अग्निं दनीमन् उपश्यन् शुक्रेभिः अङ्गैः रजाः ततन्वान् कृतं पुनानः कविभिः पवित्रैः शोचिः वसानः परि आयुः अपां श्रियः विमीतिः बृहतीः अनूनाः औराजासिहिम् अनादतीः अदब्धाः दिवः यह्वीः अवसानाः अनग्नाः सनाः अत्र जवतरः स योनीः एकं गर्भं दधिरेः सप्तवाणीः स्तीर्णाः अस्या संहताः विश्वरूपाः घृतस्य योनो स्रवथे मधूनाम् अस्थोः अत्र धेनवाः पिन्वामानाः महीति दस्मस्य मातरः समीची इति समीची अभ्रानः सोनो इति सहसानः वि अद्योत् तथा नः शुक्रारभ दद्भ्रानः सोनो इति सहसः वि अद्योत् तथा नः शुक्रारभसा वपुंषि ष्टोतन्ति धाराः मधुनः घृतस्य वृषा यत्र ववृधे काव्येन पितुः चित ऊधः जनुषः विवेदा वि अस्य धाराः असृजत् विधेनाः गुहा आचरन्तं सखिभिः शिवेभिः दिवः यह्वीभिः न गुहा बभूव पितुः च गर्भं जनितुः च बभ्रेः पूर्वीः एकः अधिकृत पीप्यानाः वृष्णे सपत्नी इति सपत्नीषु च जे सबन्धो इति स बन्धो उभेति अस्मै मनुष्ये ये इति नीपाहि वरो महान् अनिबाधे ववर्ध आपाः अग्निं यशसः संहि पूर्वीः ऋतुस्य योनो अशगत् दमूनाः जामीनाम् अग्निः अपसि सुसृणाम् अक्रहान बभ्रिः समिथे महीनां दृक्षेजाः सूनवेभाः रजीकः उत उस्त्रियाः जनिताजः जजान अपां गर्भाः नृतामः जह्वः अग्निः अपां गर्भं दर्शतम् ओषधीनां मना जजान सुभगः विरूपं देवासाः चित् मनसा संहि जग्मुहोपनिष्ठं जातं तवसं दुवस्यन् बृहन्ताः इति भानवाः भाः रजीकम् अग्निं सटन्त विद्युताः न शुक्राः गुहा इव वृद्धं सदासि स्वे अन्तः अपारे ऊर्वे अमृतं दुहानाः ईळे च त्वः गजामानः हविभिः ईळे सखे त्वं मतिं निकामः देवैः अवाहामिमिः संचरित्रे रक्षा च नहादम्येभिः अनीकैः उपक्षेताराः तव प्रणीतेः अग्निः विश्वानि धन्यः तथा आनाः सुरेता सा शवा सा तुञ्जामानाः अभीस्याम पृतना यो न अदेवान् आदेवानाम् अभवः केतुः अग्निः मन्द्रः विश्वानि काव्यानि विद्वान् प्रतिमर्तान् अवासरः दमूनाः अनु देवान् रथिरः जासि साधन् नीदुरोणे अमृताः मृत्यानां राजा ससादा विदथानि साधन् हृता प्रातीकः उर्विया वि अद्योत् अग्निः विश्वानि काव्यानि विद्वान् आनहाकैः सख्येभिः शिवेभिः महान् महीभिः ऊतिभिः सरण्यन् अस्मीति रियं बहुलं संतर्त्रं सुवाचं भागं यशसं कृथीनः एतातिः अग्निः जनीमसनानि प्रापूर्व्याय नूतनानि वोचं महान्ति वृष्णेः सवाना कृता इमा जन्मन् निहितः जातवेदाः विश्वामित्रेभिः इध्यते अजस्रः तस्या भुजं सुमतो यज्ञस्य अपि भद्रे सौमनसे स्याम इमं यज्ञं सहसा वन् त्वं नः देवात्राधेहि सुक्रतो इति सुक्रतोररानः
प्रायंसि होतः बृहतीः इषः नः अग्नेः मही द्रवीणम् आयरस्व इळाम् अग्नेः पुरदं संसनिं गोः शश्वतत्तमं हवामानाय साधा स्यात् नः सोनुः तनाजः विजा वा अग्नेः सातेः सुमतिः भूतो अस्मीति वैश्वानराजाधिषणां मृतवृधे घृतं न पूतम् अग्निरे जनामसि द्विता होतारं मनुषः च वाघताः धिरार्थं न कुलीशः संरण्वति सः रोचगते जनुषा रोदासि इति उभेति सः मात्रोः अभवत् पुत्रः ईड्याः हव्यवाट् अग्निः अजराः चनाः हितः दभाः विषाम् अतीचिः विभावासुः कृत्वा दक्षस्य तुरोषः विधर्मणि देवासाः अग्निं जनयन्त चित्तिभिः रुचानं भानुनः ज्योतिषा महाम् अत्यं न वाजं सनिष्यन् उपाब्रुवे आमन्द्रस्य सनिष्यन्ताः वरेण्यं वृणीमहे अह्राजं वाजं ऋग्बिजं रातिं भृगूनाम् उषिजं कवि क्रातुम् अग्निं राजन्तं दिव्येन शोचिषा अग्निं सुम्नादधिरेः पुरः जनाः वाजश्रवसं इह वृक्तबर्हिषः यथा स्रोचः सुरुचं विश्वदेव्यं रुद्रं यज्ञानां साधात् इष्टिम् अपसां पावाकशोचे तवा हि क्षयं परिहोताः यज्ञेषु वृक्तबर्हिषः नराः अग्नेः दुवाः इच्छमानासः आप्यम् उप आसतेः द्रवीणं धेहितेभ्यः उप आसतेः द्रवीणं आसतेः उप द्रवीणं देहितेभ्यः आरोदासि इति अपृणत् आस्वाहा महत् जातम् इत येनम् अपसाः अधारयन् सः अध्वराजा परिनीयते कविः अत्याह न वारसातरे चनाः हितः नमस्यता हव्यदातिं सुअध्वरं दवस्यता दम्यं जातवेदसं रथीः ऋतस्य बृहतः विचर्षणिः अग्निः देवानाम् अभवत् पुरः हीतः तिस्रः रह्वस्य संइधः परित्मनः अग्नेः अपुनन् उषिजाः अमृत्यवः तासाम् एकाम् अदाधो मर्त्ये भुजम् ओङ्गिति लोकम् ओङ्गिति द्वेति उपजामिम् ईतुः विशां कविं विष्पतिं मानुषीः इषाः संसीम् अकृण्वन् स्वधीतिं न तेजासे सः उतवताः निवताः जातीवेवीषत् सः गर्भं येषु भुवनेषु दीधरत् सः जिन्वतेः जठरेषु प्रजग्निवान् वृषा चित्रेषु नानादत् न सिंहः वैश्वानरः पृथुपाजाः अमर्त्यः वसोरत्नः ददामानः वीदाशुषे वैश्वानरः प्रत्नच्छानाकम् आरुहत् दिवः पृष्ठं बन्धामानः सुमन्मभिः सः पूर्ववत् जनयन् जन्तवेधनं समानम् अज्वं परीयेति जागृभिः ऋतवानं यज्ञं विप्रम् उक्थ्यम् आयं दधे मातरिष्वादिवीक्षयं तं चित्रयामं हरिकेशम् ईमहे सुदीतिम् अग्निं सुवितायानव्यासे शुचिं न यामन्न इशिरं स्वहादृशं केतुं दिवः रोचन स्थामुषः बुधम् अग्निं मूर्धानं दिवः अप्राते स्कुतं तम् ईमहे नमसा वाजिनं बृहत् मन्द्रं होतारं शुचिम् अद्वाजाविनं दमोनसम् उक्थ्यं विश्वचर्षणिं रथं न चित्रम् अपूषाय दर्शितं मनोहितं सदम् इत राजः ईमहे वैश्वानराजा पृथुपाजा सेविपाः रत्नः विधन्ता धरुणेषु गातावे अग्निः देवान् अमृताः दवस्यति अथ धर्माणि सनता न दूदशत अन्तः दूतः रोदासि इति दस्मः ईयते होतानि सत्तः मनुषः पुरः हीतः क्षयं बृहन्तं परिभूषिति द्युभिः देवेभिः अग्निः इषितः धिरावासुः केतुं यज्ञानाहं विदथस्य साधानं विप्रासः अग्निं महयन्त चित्तिभिः अपांसि यस्मिन् अधिसंदधो गिरः तस्मिन् सुम्नानि यजमानः आचके पिता यज्ञानाम् असुरः विपः चितां विमानम् अग्निः वगिनं च वाघताम् आविवेश रोदसी इति भूरिवर्पसा पुरप्रियः भन्दते धामभिः कविः चन्द्रम् अग्निं चन्द्रराचं हरिव्रतं वैश्वानरम् अप्सुदं स्वहाविदं विगाहं तूर्णिं तवीषिभिः आवृतं भूर्णिं देवासाः इह सुश्रियं दधो अग्निः देवेभिः मनुषः च जन्तुभिः तन्वानः यज्ञं पुरुपेशा संधिजा रथीः अन्तः एतेः साधादिष्टिभिः जीरः दमूनाः अभिषस्ते चातानः अग्नेः जरस्वासु अपत्ये आयोनि ऊर्जा पिन्वस्वासम् इषाः दिदीहीनः वरांसि जिन्वा बृहतः च जागृवे उषिक देवानाम् असि स्वकृतोः विपां
विष्पतिं यह्वम् अतिथिं नराः सदा यन्तारं धीनाम् उषिजं च वाघताम् अध्वराणां चेतानं जातवेदसम्प्राशंसन्ति नमसा ज्योतिभिः वृधे विभावा देवः सुवर्णाः परीक्षितीः अग्निः बभूव शवासा सुमतिराथः तस्या व्रतानि भूरि पोषिणः वदम् उपाभूषे मादमे आसुवृत्तिभिः वैश्वानरा तव धामानि आचकेः येभिः स्वहावित अभावः विचक्षण जातः अपृणः भवानानि रोदासि इति अग्नेः ता विश्वा परिभोः असीत्मनः वैश्वानरस्य दंसनाभ्यः बृहत् अरीणात् एकाः सु अपश्यद कविः उभा पितरः महयन् अजायत अग्निः द्यावा पृथिवीति भूरिरेतसा समित सामित सुमनाः बोधि अस्मीति शुचा शोचा सुमतिं रासीवस्वाः आदेव देवान् इरथ आजा वक्षे सखा सखेन सुमनाः यक्षि अग्ने यं देवासाः त्रिः अहन् आयजन्ते दिवे दिवे वरुणः मित्रः अग्निः सः इमं यज्ञं मधुमन्तं कृथीनः तनो नपात् घृतयोनिं विधन्तं प्रादीधीतिः विश्वः राजिगाति होतारम् इळः प्रथमं यजद्धि अच्छा नमः भिः वृषभं मन्दद्धि सः देवान् यक्षित इषितः यजीयान् ऊर्ध्वः वहां गातुः अध्वरे अकारी ऊर्ध्वा शोचींषि प्रस्थिता रजांसि दिवः वहानाभानि असादिहोतास्त्रीमहि देवाव्याचाः विबर्हिः सप्तहोत्राणि मनसा वृणानाः इन्वन्तः विश्वं प्रति यन्नृतेन नृपेशा सह विदुषेषु प्राजाताः अभि इमं यज्ञं विचरन्त पूर्वीः आभन्दामाने इति उषसौ उपाक्य इति उता स्मरेते इति तन्वा विरोपे इति विरोपे यथा नः मित्रः वरुणः जुजोषित इन्द्राः मरुत्वान् उत वहामहभिः दैव्या होतारा प्रथमानि ऋञ्जः सप्त पृक्षासाः सुधरा मदन्ति ऋतं शंसन्तः ऋतम् इत ते अहो अनुवृतं व्रतपाः दीध्यानाः आभाराति भारातिभिः सज्जोषाः इला देवैः मनुष्येभिः अग्निः सरस्वती सारस्वतेभिः अर्वाक् तिस्रः देवीः बर्हिः आ इदं सदन्तो तत् नः तुरीपम् अध पोषगित्नो देव त्वष्टः वीरनः स्यस्वेतस्यस्व यतः वीरः कर्मण्यः दक्षः युक्तग्रहः वाजाते देव कामः वनस्पते अवासजा उपादेवान् अग्निः हविः शमिता सुददाति सः इत उङ्गिति होता सत्यतारः यजाति यथा देवानां जनीमानि वेद आयाहि अग्निः संविधानः अरवाङ्ग इन्द्रेण देवैः रथं तुरेभिः बर्हिः नः आस्ताम् अदितिः पुत्रा स्वाहा देवाः अमृताः मादगिन्ताम् प्रति अग्निः उषसाम् अग्रम् प्रति अग्निः उषसः चेकीतानः अबोधि विप्राः पदवीः कवीनां पृथुपाजाः देवगितभिः समिद्धः अपाद्वारातमसः वह्निः आवृत्य आवः प्रा इत उङ्गिति अग्निः ववृथे स्तोमेभिः गिभिः स्तोतॄणां नमस्याः उक्थैः पूर्वीः ऋतस्य संदृशः चकानः संदूतः अद्योत् उषसः विरोके अधायि अग्निः मानुषेषु विक्षु अपां गर्भाः मित्रः ऋतेन साधन् आहरिगतः इरतः सानो अस्थात् अभूत् उङ्गिति विप्राः हव्याः मतीनां मित्रः अग्निः भवति यत् समिद्धः मित्रः होता वरुणः जातवेदाः मित्रः अध्वर्यो इशिरः दमूनाः मित्रः सिन्धूनाम् उत पर्वतानां पाति प्रियं नृपः अग्रं पदं वेः पाति यह्वः चरानं सूर्यस्य पाति नाभा सप्त शीर्षानम् अग्निः पाति देवानाम् उपमादं विश्वः प्रभो चक्रे ईड्यं चारु नाम विश्वानि देवः भगिनानि विद्वान् सहस्य चरम कृतवात् पदं वेः तत् इत अग्निः रक्षति अप्र इच्छन् आयोनिम् अग्निः कृतवन्तम् अस्तात् पृथो प्रागानम् उशन्तम् उशानः दीद्यानः शुचिः रश्वः पावकः पुनः पुनः मातरा नव्यासि इति करितीकः हद्यः जातः ओषादिभिः ववक्षः यदि वर्धन्ति प्रास्वाः घृतेन आपाः इव प्रपता शुम्भमानाः उरुष्यत् अग्निः पित्रोः उपास्थे उत उङ्गिति स्तुतः संविधा यह्वः अद्यौत् वर्ष्मन् दिवः अधीनाभः पृथिव्याः मित्रः अग्निः ईड्यः मातरिश्वा आदूतः वक्षत इरथ आजा देवान् उत अस्तम्भेत संविधानाकं विश्वः अग्निः भवन् उत तमः रोचनानां यदि भृगोभ्यः परि मातरिश्वा गुहा सन्तं हव्यवाहं समीधे
प्राकारवः मरणावच्यमानाः देवद्रीचीं नयता देवयन्ताः दक्षिणा वाट वाजिनीः प्राचीयेति हविः भरन्ति अग्निरे घृताचीम् आरोदासि इति अप्रणाः जायमानः उता प्रारिक्थाः अधानो प्रयज्यो इति प्रयज्य दिवः चित् अग्नेः महिना पृथिव्याः वच्यन्तान्तेः वह्नादः सप्त जिह्वाः द्यौः च त्वः पृथिवी यज्ञा सहानीहोतारं साधयन्तेः दमाज यदि विशाः मानुषीः देवयन्तीः प्रगस्वतीः ईळाते शुक्रम् अर्चिः महान् सधास्थे ध्रुवः आनि सत्तः अन्तः द्यावा माहीने इति हर्यमानः आस्क्रे इति सपत्नी इति सपत्नी अजरे इति अमृक्ते इति सबर्दुघे इति सबः दुघे गायस्याधेनो इति वृतातेः अग्नेः महतः महानीतवा कृत्वा रोदासि इति आततन्थ त्वं दूतः अभवः जायमानः त्वं नेता वृषभचर्षणीनां ऋतस्य वः केशिनः योग्याभिः घृतस्नवारोहिता धुरीधिष्व अथ आवह देवान् देवा विश्वान् स्वध्वरा कृणीत वेदः दिवः चित् आतेः रुचगन्ता रोकाः उषः विभातीः अनुभासि पूर्वीः अपः यत् अग्निः उषधकवनेषु होतोः मन्दस्यापनयन्त देवाः उरौ वः ये अन्तरिक्षे मदन्ति दिवः वः ये रोचने सन्ति देवाः ओमाः वः ये सुहवासः इरत्राः येमिरे रथ्याः अग्निः अश्वाः स रथं याहि अरवाङ् नाना रथं वः विभवाः हि अश्वाः पत्नी वतः 30 च देवान् अनस्वधम् आवह मादगस्व सः होता यस्य रोदासि इति चित् उर्वी इति यज्ञम् अभिवृधे गृणीतः प्राची इति अध्वरा एव तस्थतुः स्मेके इति स्मेके ऋतवारी ऋतजातस्य सत्य इति प्राये हरिः ओम्।